ॐ महाकाल्यै स्वाहा। ॐ सुदुर्गादेव्यै स्वाहा। ॐ तद्वयामि ब्रह्मणावन्दमानस्थलासंश्रयमानो आविर्वीयैणमानो वरुणेयोद्युरुसर्गं समानायुः प्रमोभि। ॐ ब्रह्मणे स्वाहा। ॐ ब्रह्मणे स्वाहा। ॐ ब्रह्मणे स्वाहा। ॐ मीलं विप्लवीचक्रमे तैलानि दधे पदं समूलमस्यावाक्यो सूरे स्वाहा। ॐ इदं विप्लवे स्वाहा। ॐ इदं विप्लवे स्वाहा। ॐ इदं विप्लवे स्वाहा। ॐ नमस्ते रुद्रमल्लवौदोदयिगवे नमः। बाहुभ्यामुदते नमः। ॐ श्री साम्ब सदाशिवाय स्वाहा। ॐ श्री। चलिए, अपने अपने कुल देवी देवताओं का ध्यान करेंगे। आप लोग अपने षोडश मातृका देवियों का ध्यान करेंगे। ओम गौरी पदमासुति मेधा सावित्री विजया जया देवसेना सुधा स्वाहा मातरो लोकमातर यदि पुष्टि तदा तुष्टि आत्मना कुलदेवता गणेशेनाधिकारिता वृद्धौ पूज्यास्तु षोडश। हं गणानां गणपतिगुं हवामहे प्रियाणां प्रियपतिगुं हवामहे रिधीनां देवतिगुं हवामहे मनो मम आहमयानि गर्भदमात्मयासि गर्भदम्। ॐ श्री गणपतये स्वाहा। साहाय्यं प्रश्निरकलमीरसदं मातरं पुरः पितरं च प्रियं स्वां गौर्यै स्वाहा। स्वाहा। ॐ हिरण्यरूपौ विरोगौ भाविद्रौदितः सूर्यस्यारोहतं वरुणमिन्द्रं कृतं ततश्चाद मदित्यन्दितं च पितरोऽधि वरुणोऽसि। ॐ पद्मायै स्वाहा।